शुक्रकवचम् श्रीगणेशाय नमः। ओम अस्य श्री शुक्रकवचस्तोत्रमन्त्रस्य भारद्वाज ऋषि अनुष्टुप् श्री शुक्रो देवता शुक्रप्रीत्यर्थे जपे विनियोगः। मृणालुकुन्देन्दु प्रयोजसु प्रब्रह्म पीताम्बरं प्रसृतमक्षमालिनं समस्तशास्त्रार्थविधिं महान्तं ध्यायेत् कविं वाञ्छितमर्थसिद्धये। ओम शिरो मे भार्गवः पातु बालं पातु ग्रहाधिपः नेत्रे दैत्यगुरुः पातु श्रोत्रे मे चन्दनद्युतिः पातु मे नासिकां काव्यो वदनं दैत्यवन्दिता वचनं चोषणा पातु कण्ठं श्रीकण्ठभक्तिमान् भुजौ तेजोनिधिः पातु कुक्षिं पातु मनोरजः नाभिं भृगुसुतः पातु मध्यं पातु महीप्रियः कटिं मे पातु विश्वात्मा ऊरु मे सुरपूजितः जानूं जाड्यहरः पातु जङ्गे ज्ञानवतां वरः गुल्फौ गुणानिधिः पातु पादौ वराम्बरः सर्वाण्यङ्गानि मे पातु स्वर्णमाला परिष्कृतः या इदं कवचं दिव्यं पठति श्रद्धयान्वितः न तस्य न जायते पीडा भार्गवस्य प्रसादतः। इति श्रीब्रह्माण्डपुराणे शुक्रकवचं सम्पूर्णम्।